मे दधिक्रावरुणाकारसञ्जुष्णोरस्य वादनः सरभिनामकाकर्तप्राणायकं शतानिशत् दद्धनास्नापयामि दधिक्रावरुणाकारिशं जुष्णोरस्य वादनः सरभिनामकाकर्तप्राणायकं शतानिशत् दद्धनास्नापयामि कारसञ्जुष्णोरस्य वादनः सरभिनामकाकर्तप्राणायकं शतानिशत् दद्धनास्नापयामि शुक्रामशिषोत्तरसदेव सदेव सवितोत्तनः सच्चिद्रेण पवित्रेण वसो सूर्यस्यभिः आज्येनास्नापयामि मधुवातारुदायिते मधुक्षरन्दसन्दवः माद्वेर्नः सन्तोषे मधुनक्तमतोषे मधुमागं पार्थिवरजः मधुज्योरस्तनपिताः मधुमाना वनस्पतिः मधुमागं सूर्यः मद्विरागो भवन्तनः मधुनास्नापयामि साधु पवस्य दिव्याजन्मने साधन इंद्राय सहवेतनाम्ने साधन मित्राय वरुणाय वायवे बृहस्पतिमदमागं मदाभ्यः इति शक्करेणास्नापयामि या फलनीर्या फलापुष्पया आच्चपुष्पणे बृहस्पतिप्रसूतस्थानामञ्चस्तकं हदा इति फलोदकस्नानं समर्पयामि पञ्चामृत फलोदकस्नानान्तरम् इति शुद्धोदकस्नानो ओम या फलनीर्या फलापुष्पया आच्चपुष्पणे बृहस्पतिप्रसूतस्थानामञ्चस्तकं हदा फलोदकस्नानं समर्पयामि।